जटाटवी गलज्ज्वल प्रवाह पावितस्थले गले वलं व्यलम्बितां भुजङ्गतुङ्गमालिकां डमड्डमड्डमड्डमन्निनादवद्डमर्वयम् चकार चण्डताण्डवं तनोतु नः शिवः शिवम्। जटाकटाः सद्भ्रमं भ्रमन्निलिम्पनिर्झरी विलोलवीचिवल्लरी विराजमानमूर्धनि धगद्धगद्धगज्ज्वलल्ललाटपट्टपावके किशोरचन्द्रशेखरे रतिः प्रतिक्षणं मम। धराधरीन्द्रनन्दिनी विलासबन्धुबन्धुरः स्फुरद्दिगन्त सन्तति प्रमोदमानुमानसे। कृपाकटाक्षधोरणी निरुद्धदुर्धरापदी क्वचिद्दिगम्बरे मनो विनोदमेतु वस्तुनि। जटाभुजङ्गपिङ्गलस्फुरत्फणामणिप्रभा कदम्बकुङ्कुमद्रवप्रलिप्तदिग्वधूमुखे मदान्धसिन्धुरस्फुरः भगुत्तरीयमेदुरे मनोविनोदमद्भुतं बिभर्तभूतभर्तरी। सहस्रलोचन प्रवृत्य शेषलेखशेखरः प्रसूनधूलिधोरणी विदूषराङ्घ्रिपीठभू भुजङ्गराजमालय निबद्धजातजूटकः श्रिये चिराय जायतां चकोरबन्धुशेखरः। ललाटचत्वरज्वलल् धनञ्जय स्फुलिङ्गभा निपीतु पञ्चसायकं नमन्निलिम्पुनायकम्। सुधामयूखलेखया विराजमानशेखरम् महाकपालि सम्पदे शिरोजकालमस्तु नः। करालभालपट्टिका धगद्धगद्धगज्ज्वलल् धनञ्जयाहुतिकृतः प्रचण्ड पञ्चसायके धराधरीन्द्रनन्दिनी उचाग्रचित्रपत्रकः प्रकल्पनैकशिल्पनी त्रिलोचने रतिर्मम। नवीनमेघमण्डली निरुद्धदुर्धरस्फुरत् कुहूनिशीथिनी तमः प्रबन्धबद्धकन्धरः निलिम्पनिर्झरीधरः सनोतु कृत्तिसिन्धुरः कलानिधानबन्धुरः श्रियं जगद्धुरन्धरः। प्रफुल्लनीलपङ्कजप्रपञ्चकालिमप्रभा वलम्बिकण्ठकन्धरीरुचिप्रबद्धकन्धरम्। स्मरच्छिदं पुरच्छिदं भवच्छिदं मखच्छिदं गजच्छिदान्धकच्छिदं समन्तकच्छिदं भजे। अथर्व सर्वमङ्गला कला कदम्बमञ्जरी रसत्प्रवाह माधुरी विजृम्भणा मधुव्रतम्। स्म्रान्तुकं पुरान्तुकं भवान्तुकं मखान्तुकं गजान्तुकान्धकान्तुकं तमन्तकान्तुकं भजे। जयत्वदभ्रविभ्रमभ्रमद्भुजङ्गमश्वशा विनिर्गमत्क्रमस्फुरत्करालभालहव्यवात् धिमिद्धिमिद्धिमिध्वनन् मृदङ्गतुङ्गमङ्गला ध्वनिक्रमः प्रवर्तितप्रचण्डताण्डवः शिवः। दृशद्विचित्रतल्पयोर्भुजङ्गमौक्तिकस्त्रजोर्गरिष्ठरत्नलुष्ठयोः सुहृद्विपक्षपक्षयोः तृणारविन्दचक्षुषो प्रजामही महीन्द्रयोः समप्रवृत्तिकः कदा सदा शिवं भजाम्यहम्। कदा निलिम्पनिर्झरी निकुञ्जकोटरे वसन् विमुक्तदुर्मतिः सदा शिरस्थमञ्जलिं वहन्। विमुक्तलोललोचनो ललामभाललग्नगः शिवेति मन्त्रमुच्चरन् कदा सुखी भवाम्यहम्। निलिम्पुनाथ नागरी कदम्बमौलिमल्लिका निकुम्पनिर्झरच्छरन् मधुस्मिका मनोहरा। तनोक्तु नः मनोमुदं विनोदनी महर्निशम्। परिभ्रमन् परं पदं गजस्ति त्वां साचया। इमं हि नित्यमेवमुत्तमुत्तमोत्तमं स्तवम् पठन् स्मरन् ब्रुवन् नरो विशुद्धिमेति सन्ततम्। हरे गुरौ सुभक्तिमासु याति नान्यथा गतिम्। विमोहनं हि देहिनां सुशङ्करस्य चिन्तनम्। विमोहनं हि देहिनां सुशङ्करस्य चिन्तनम्। विमोहनं हि देहिनां सुशङ्करस्य चिन्तनम्। पूजावसानसमये दशवक्त्रगीतं यः शम्भुपूजनपरं पठति प्रदोषे तस्य स्थिरां रथगजेन्द्रतुरङ्गयुक्तां लक्ष्मीं सदैव सुमुखीं प्रददाति शम्भुः। इति श्रीरावणकृतं शिवताण्डवस्तोत्रं सम्पूर्णं। शंकर भगवान की जय।